अथ अट्टालसुन्दराष्टकम्। विक्रमपाण्ड्य उवाच। कल्याणाचलकोदण्डकान्तदोर्दण्डमण्डितं कबलीकृतसंसारं कलये अट्टालसुन्दरम्। कालकूटप्रभाजालकलङ्कीकृतकन्धरं कलाधरं कलामौलिं कलये अट्टालसुन्दरम्। कालकालं कलातीतं कलावतं च निष्कलं कमलापतिसंस्तुत्यं कलये अट्टालसुन्दरम्। कान्तार्धं कमनीयाङ्गं करुणामृतसागरं कलिकल्मषदोषघ्नं कलये अट्टालसुन्दरम्। कदम्बकाननाधीशं काङ्क्षितार्थसुरद्रुमं कामशासनमीशानं कलये अट्टालसुन्दरम्। सृष्टानि मायया येन ब्रह्माण्डानि बहूनि च रक्षितानि हतान्यन्ते कलये अट्टालसुन्दरम्। स्वभक्तजनसन्तापपापापद्भङ्गतत्परं कारणं सर्वजगतां कलये अट्टालसुन्दरम्। कुलशेखरवंशोत्थभूपानां कुलदैवतं परिपूर्णं चिदानन्दं कलये अट्टालसुन्दरम्। अट्टालवीरश्रीशम्भोरष्टकं वरमिष्टदं पठतां शृण्वतां सद्यस्तनोतु परमां श्रियम्। इति श्रीहालास्यमाहात्म्ये विक्रमपाण्ड्यकृतम् अट्टालसुन्दराष्टकम्। न हि शिवस्नेह न तु शिवप्रेम नोऽयं दयावान् करुणाकर न वा प्रार्थयतं शिवं तव सुखाय शिव तु सम्पूर्ण